भगवद्गीता चाप्टर् त्री कण्टिन्युवेशन् श्लोका नम्बर् ट्वेण्टि वन् यद्यथा चरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्तयेव च कर्माणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः सर्वशः उत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं सङ्गरस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः स ः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद् सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेतं जनयेत् अज्ञानं कर्मसङ्गिनाम् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमानानि गुणैकर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्वविद् महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः गुणकर्मसु न कृत्स्नविदो मन्दात् कृत्स्नविद्नस्विचालयेत् मयि सर्वाणि कर्माणि सन् निराशीर्निर्ममो भूत्वा